ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्ठुप् छन्दः चामुण्डा देवता अङ्गन्या सोक्तमातरो बीजम् दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यम् परमम् लोके सर्वरक्षाकरम् नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने प्रथमम् शैलपुत्री च द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमादेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रीति महागौरीति चाष्टमम् नवमम् सिद्धिदात्री च नव दुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणम् गताः न तेषाम् जायते किञ्चित् अशुभम् रणसङ्कटे नापदम् तस्य पश्यामि शोकदुःखभयम् नहि यैस्तु भक्त्या स्मृता नूनम् तेषाम् वृद्धि प्रजायते ये त्वाम् स्मरन्ति देवेशि रक्षसे तान्न संशयः प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुलाः शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम् खेटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शार्गमायुधमुत्तमम् दैत्यानाम् देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्तम् देवानाम् च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि माम् देवि दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिनी प्राच्याम् रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराही नैऋत्याम् खड्गधारिणी प्रतीच्याम् वारुणी रक्षेत् वायव्याम् मृगवाहिनी उदीच्याम् पातु कौमारी ऐशान्याम् शूलधारिणी ऊर्ध्वम् ब्रह्माणि मे रक्षेत् अधस्ताद्वैष्णवी तथा एवम् दश दिशो रक्षेत् चामुण्डा शववाहना
जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्डा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे च मृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकां नलकूबरी स्कन्दयो खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखांशूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं बुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान्दंष्ट्राकराली च केशाञ्चैर्वोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसानि अस्ति मेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्षतु चण्डिके पन्थानं सुपथा रक्षेत् मार्गं क्षेमथा राजद्वारे महालक्ष्मी विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदि चेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं
प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेष्व पराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्व पराजितः जीवेत् वर्षशतम् साग्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरम् जङ्गमम् चैव कृत्रिमम् चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिकाः सहजा पुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डागिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेत्राज्ञः तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डित भूतले जपे सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा यावद्भूमण्डलम् धत्ते सशैलवनकाननम् तावत् तिष्ठति मेरिन्याम् सन्ततिः पुत्रपौत्रिकी देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः लभते परमम् रूपम् शिवेन सह मोदते ॐ ॐ अस्य श्री अर्गला स्तोत्र महामन्त्रस्य विष्णुर्ऋषिः अनुष्ठुप् छन्दः श्रीमहालक्ष्मी देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते जय त्वम् देवि चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते मधुकैढव विद्रा विविधातृवरदे नमः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि महिषासुर निर्नाशि भक्तानाम् सुखदे नमः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्ड विनाशिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपम् देहि जयम् देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वम् त्वाम् चण्डिके व्याधिनाशिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि
चण्डिके सततम् ये त्वाम् अर्चयन्तीह भक्तितः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यम् देहि मे परमम् सुखम् रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विधेहि द्विषताम् नाशम् विधेहि बलमुच्चकैः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणम् विधेहि परमम् श्रियम् रूपम् देहि जयम् देहि यशो देहि द्विषो जहि सुरासुरशिरो रत्न निघृष्ट चरणेऽम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विद्यावन्तम् यशस्वन्तम् लक्ष्मीवन्तम् जनम् कुरु रूपम् देहि जयम् देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपम् देहि जयम् देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देवि प्रचण्ड दोर्दण्ड दैत्यदर्प विनाशिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देवि भक्तजनोद्धाम दत्तानन्दोदयेऽम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि पत्नीम् मनोरमाम् देहि मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसार सागरस्य कुलोद्भवाम् इदम् स्तोत्रम् पठित्वा तु महास्तोत्रम् पठेन्नरः स तु सप्तशती सङ्ख्या वरमाप्नोति सम्पदा। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्ठुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सौमार्धधारिणे। सर्वमेतद्विजानीयात् मन्त्राणामभिकीलकम् सोऽपि क्षेमम् अवाप्नोति सततम् जाप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवताम् देवि स्तोत्रमात्रेण सिध्यति। न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिध्येत सर्वमुच्चाटनादिकम्। समग्राण्यपि सिध्यन्ति लोकशङ्कामिमाम् हरः कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम्। स्तोत्रम् वै चण्डिकायास्तु तच्च गुप्तम् चकारसः समाप्तिर्न च पुण्यस्य ताम् यथावन्नियन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेवम् न संशयः कृष्णायाम् वा चतुर्दश्याम् अष्टम्याम् वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसिद्ध्यति
इत्थं रूपेण कीलेन महादेवेन कीलितम् योनिष्कीलाम् विधायैनाम् नित्यम् जपति संस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यडतस्तस्य भयम् क्वापीह जायते नापमृत्युवशम् याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुण्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदम् प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यम् यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तूयते सा न किम् जनैः ॐ महामायेति याम् भवान् ब्रवीति कथमुत्पन्ना सा कर्मा स्याश्च किम् द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम् वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिः तया सर्वमिदम् ततम् तथापि तत्समुत्पत्तिः बहुधा श्रूयताम् मम देवानाम् कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्राम् यदा विष्णुः जगत्ये कार्णवीकृते आस्थीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् तुष्टावयोगनिद्राम् ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयाम् विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणीम् निद्राम् भगवतीम् विष्णोः अतुलाम् तेजसप्रभुः ब्रह्मोवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वम् देव जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वम्
स्थितिरूपा च पालने तथा संकृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिः मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिः त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुशुण्डी परिघायुध सौम्या सौम्यतराशेष सौम्येभ्यस्तु अतिसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पादाद्धियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतु महेश्वरः विष्णुः शरीरग्रहण महमीशानयेव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्तं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उक्तस्थौ च जगन्नाथः तथा भुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सददृशे च तौ मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावक्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो ब्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येण वरेणात्र एतावद्धिवृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गदितो भगवान् कमले क्षणः आवाम् जहिनयत्रोर्वी
సలిలేన పరిప్లుత ఋషిరువాచ తథేత్యుక్త్వా భగవత శంఖచక్రగదాభృత కృత్వా చక్రేణ వైచ్ఛిన్నే జగణే శిరసీతయోః ఏవమేషా సముత్పన్నా బ్రహ్మణా సంస్తుతా స్వయం ప్రభావమస్యా దేవ్యాస్తు భూయ శృణు వదామి తే. మహాలక్ష్మీ ధ్యానం. ఓం అక్షస్రక్ పరశుంగదేషు కులిశం పద్మం ధనుకుండికాం దండం శక్తిమసిం చ చర్మ జలజం ఘండాం సురాభాజనం శూలం పాశ సుదర్శనే చ దదతీం హస్తై ప్రవాల ప్రభాం సేవే సౌరిభమర్దినీమిహ మహాలక్ష్మీం సరోజస్థితాం. ఓం హ్రీం ఋషిరువాచ దేవాసురమభూద్యుద్ధం పూర్ణమబ్దశతం పురా మహిషే సురాణామధిపే దేవానాం చ పురందరే తత్రాసురైర్మహావీర్యైర్దేవసైన్యం పరాజితం జిత్వా చ సకలాన్ దేవానింద్రో భూన్మహిషాసురః తతః పరాజితా దేవా పద్మయోనిం ప్రజాపతిం పురస్కృత్య గదాస్తత్ర యత్రేష గరుడధ్వజౌ యథా వృత్తం తయోస్తద్వన్ మహిషాసురచేష్టితం త్రిదశా కథయామాసుర్దేవాభిభవ విస్తరం సూర్యేంద్రాగ్ననిలేందూనాం యమస్య వరుణస్య చ అన్యేషాం చాధికారాన్ స స్వయమేవాధితిష్ఠతి స్వర్గాన్ నిరాకృతా సర్వే తేన దేవగణా భువి విచరంతి యథా మర్త్యా మహిషేణ దురాత్మనా ఏతద్వక్కథితం సర్వమమరారి విచేష్టితం శరణం వప్రపన్నాస్మో వధస్తస్య విచింత్యతాం ఇత్థం నిశమ్య దేవానాం వచాంసి మధుసూదనః చకారకోపం శంభుశ్చ భృకుటీకుటిలాననౌ తతోతికోపపూర్ణస్య చక్రిణో వదనాత్తతః నిశ్చక్రామమహత్తేజో బ్రహ్మణః శంకరస్య చ అన్యేషాం చైవ దేవానాం శక్రాదీనాం శరీరతః నిర్గతం సుమహత్తేజస్తచ్చైక్యం సమగచ్చత అతీవ తేజసకూటం జ్వలంతమివ పర్వతం దదృశుస్తే సురాస్తత్ర జ్వాలా వ్యాప్త దిగంతరం అతులం తత్ర తత్తేజస్ సర్వదేవ శరీరజం ఏకస్తం తదభూన్నారీ వ్యాప్త లోకత్రయం త్విషా యదభూచ్ఛాంభవం తేజస్తేజా జాయత తన్ముఖం యామ్యేన చాభవన్ కేశా బాహవో విష్ణు తేజసా సౌమ్యేన స్తనయోర్యుగ్మం మధ్యం చైంద్రేణ చాభవత్ వారుణేన చ జంఘోరూ నితంబస్తేజసా భువః బ్రహ్మణస్తేజసా పాదౌ తదంగుల్యోర్క తేజసా వసూనాం చ కరాంగుల్యః కౌబేరేణ చ నాసికా తస్యాస్తు దంతా సంభూతా ప్రాజాపత్యేన తేజసా నయనత్రితయం జజ్ఞే తథా పావక తేజసా భ్రువౌ చ సంధ్యయోస్తేజ శ్రవణావలినస్య చ అన్యేషాం చైవ దేవానాం సంభవస్తేజసాం శివ తతః సమస్త దేవానాం తేజో రాశి సముద్భవాం తాం విలోక్యముదం ప్రాపురమరా మహిషార్దితాః శూలం శూలాద్వి నిష్కృష్య దదౌ తస్యై పినాకధృక్ చక్రం చ దత్తవాన్ కృష్ణః సముత్పాట్య స్వచక్రతః శంఖం చ వరుణః శక్తిం దదౌ తస్యై హుతాశనః మారుతో దత్తవాంశ్చాపం బాణపూర్ణే తథేషుధి వజ్రమింద్రః సముత్పాట్య కులిశాదమరాధిపః దదౌ తస్యై సహస్రాక్షో గండామైరావతాద్గజాత్ కాలదండాద్యమోదండం పాశం చాంబుపతిర్దదౌ ప్రజాపతిశ్చాక్షమాలాం దదౌ బ్రహ్మాకమండలుం సమస్త రోమకూపేషు నిజ రశ్మీందివాకరః
कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुम् चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यम् च दंशनम् अमलान पङ्कजाम् मालाम् शिरस्युरसि चापराम् अददज्ज्वलधिस्तस्यै पङ्कजम् चाति शोभनम् हिमवान् वाहनम् सिंहम् रत्नानि विविधानि च ददावशून्यम् सुरया पानपात्रम् दनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै दत्तेय पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैर्साट्टहासम् मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितम् नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुस्सकलालोका समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यम् अमरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्तु रुदायुधाः आकिमेतदिति क्रोधाराभाष्य महिषासुरः अभ्यधावत तम् शब्दमशेषैरसुरैर्मृतः स ददर्श ततो देवीम् व्याप्तलोकत्रयाम् त्विषा पादाक्रान्त्या नत भुवम् किरीटोल्लिखिताम्बराम् क्षोभिता शेष पातालाम् धनुर्ज्या निःस्वनेन ताम् दिशो भुज सहस्रेण समन्दाद्व्याप्य संस्थिताम् ततः प्रववृते युद्धम् तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपित दिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानाम् च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसि लोमा महासुरः अयुतानाम् शतैः षड्भिर्बाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः मृतो रथानाम् कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानाम् च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानाम् दन्तिनाम् तथा हयानाम् च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्ति केचित् पाशांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निज शस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका त एव सद्य सम्भूता गणा शतसहस्रशः युयुधुस्थे परशुभिर्बिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणा शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे
ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपादैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशम् हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शरोघेण कृता केचिद्रणाजिरे शल्यानुकारिण प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्चिन्ना छिन्न ग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्न जङ्घास्त्वपरे पेतुरुर्व्याम् महासुराः एकबाह्वक्षिचरणा केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीत परमायुधाः न मृदुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्न शिरस खड्गशक्तिरिष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र विसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तदाम्बिका निन्येक्षयम् यथा वह्निस्तृणदारुमहाचयम् स च सिंहो महानादमुत्सृजन् दुतकेसरः शरीरेभ्यो मरारीणाम् असूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् तुतुषुर्देवा पुष्पवृष्टिमुचो दिवि